पूर्णचन्द्रावयस्य लक्ष्मीप्रकाशोनामदेवत्यः अश्वरो यमादो यमानस्य चन्द्रगोत्रस्य यमामन्त्रामदेवस्य विजयनामदेवत्यः हरिदेवनामदेवस्य हरिदेवनामदेवत्यः भवदेवगोत्रस्य पारनामदेवस्य श्रीमन्नामदेवत्यः उल्लाखगोत्रस्य वीरदेवनामदेवस्य राणीनामदेवत्यः पुराणगोत्रस्य लिङ्गनामदेवस्य इक्ष्वाकुगोत्रोद्भवस्य धर्मनामदेवस्य श्रीनामदेवत्यः हरिदेवनामदेवत्यः दात्रनामदेवत्यः जन्मगोत्रोद्भवस्य धर्मेनामदेवस्य रामनामदेवत्यः अपूर्वनामदेवत्यः वादनामदेवत्यः उल्लाखगोत्रस्य कृष्णानामदेवस्य पद्मावतीनामदेवत्यः नरेन्द्रनामदेवस्य गान्धर्वनामदेवस्य हरिदेवगोत्रस्य कालेश्वरनामदेवस्य लक्ष्मीनामदेवत्यः उल्लाखगोत्रस्य प्रसादनामदेवस्य रामनामदेवत्यः वीरगोत्रस्य सत्यनारायणनामदेवस्य अजितानामदेवत्यः गोविन्दगोत्रस्य नरेन्द्रनामदेवस्य सीताभारतनामदेवत्यः गणगोत्रस्य वेंकटेश्वरनामदेवस्य नामलक्ष्मीनामदेवत्यः हरिगोत्रस्य सत्यनारायणनामदेवस्य राणीनामदेवत्यः विपुलगोत्रस्य क्रान्तिकुमारनामदेवस्य ललितानामदेवत्यः वेणुगोत्रस्य उल्लालनामदेवस्य कविकुमारनामदेवत्यः मदनगोत्रस्य विक्रीडनामदेवस्य त्रिलक्ष्मीनामदेवत्यः नित्यभागवतस्य उदयगोत्रनामदेवस्य शान्तिनामदेवत्यः जगन्नाथस्य धारिनामदेवस्य रुक्मिणीनामदेवत्यः विनयगोत्रस्य सत्यनारायणनामदेवस्य प्रवीणनामदेवत्यः भद्रगोत्रस्य राधानामदेवत्यः त्रिवेणीनामदेवस्य अनुषानामदेवत्यः विपुलगोत्रस्य कुमारनामदेवस्य हरिनामदेवत्यः नवगोत्रस्य कोटिनामदेवस्य राधानामदेवत्यः सत्यनारायणनामदेवस्य कृष्णकुमारनामदेवत्यः वडगोत्रस्य वेंकटेश्वरनामदेवस्य श्रीधरचोदनामदेवत्यः कोटिनामदेवस्य धनामदेवस्य हरिनामदेवत्यः भागवतकुमारगोत्रस्य चंद्रानायकनामदेवस्य कालीवायनामदेवत्यः वडगोत्रस्य वेंकटेश्वरनामदेवस्य जगन्नाथनामदेवत्यः उल्लाखगोत्रस्य रामगोत्रेश्वरनामदेवस्य गोदानामदेवत्यः कुमारगोत्रस्य सत्यनारायणनामदेवस्य मणिश्रीनामदेवत्यः वडगोत्रस्य हर्षवर्धननामदेवस्य जयनव्यानामदेवत्यः हरिगोत्रस्य सत्यनारायणनामदेवस्य ऋतुकुमारनामदेवत्यः वेणुगोत्रस्य वेणुगोत्रस्य दुर्योधनामदेवत्यः पब्बालगोत्रस्य नामदेवनामदेवस्य ध्रुवनामदेवत्यः विष्णुगोत्रस्य वेंकटेश्वरनामदेवस्य मन्दारनामदेवत्यः विपुलगोत्रस्य चैतन्यनामदेवस्य नामदेवत्यः वासुदेवगोत्रस्य मोहननामदेवस्य लक्ष्मीनामदेवत्यः विपुलगोत्रस्य मोहननामदेवस्य पद्मावतीनामदेवत्यः जगन्नाथस्य लक्ष्मीनामदेवस्य लक्ष्मीनामदेवत्यः राजगोत्रस्य विजयनामदेवस्य सत्यनामदेवत्यः भद्रगोत्रस्य वेंकटकुमारनामदेवत्यः वरदनामदेवत्यः लोकेश्वरनामदेवस्य रामगोत्रस्य रामानामदेवस्य राधेश्वरनामदेवस्य वरदगोत्रस्य नागेश्वरनामदेवस्य रामराज्यनामदेवत्यः हरिश्रीनिवासस्य चनीरगोत्रस्य जीवानामदेवस्य कोटीश्वरनामदेवत्यः मंगलगोत्रस्य राधानामदेवस्य राजलक्ष्मीनामदेवत्यः कुमारगोत्रस्य सत्यनारायणनामदेवस्य विजयलक्ष्मीनामदेवत्यः विनोदगोत्रस्य वेंकटेश्वरनामदेवस्य कुमारनामदेवस्य मुनिरानामदेवस्य विपुलगोत्रस्य भानुविद्यनामदेवस्य ललितानामदेवत्यः उडुपालगोत्रस्य जीवनामदेवस्य वीरेन्द्रनामदेवत्यः अक्षत्रगोत्रस्य नागेश्वरनामदेवस्य राघवनामदेवत्यः विपुलगोत्रस्य नागेश्वरनामदेवस्य दिनेन्द्रनामदेवत्यः गोत्रस्य कुमारनामदेवस्य काव्यनामदेवत्यः विपुलगोत्रस्य वेंकटरामनामदेवस्य वाणीनामदेवत्यः कमलभारगोत्रस्य वेंकटेश्वरनामदेवस्य देवनामदेवत्यः वेणुगोत्रस्य वेंकटेश्वरनामदेवस्य कुमारनामदेवत्यः विपुलगोत्रस्य दैत्यराजनामदेवस्य पार्वतीनामदेवत्यः मामलगोत्रस्य वेंकटकुमारनामदेवत्यः नेत्रनामदेवस्य नन्दकुमारनामदेवस्य जनगणगोत्रस्य कृष्णानामदेवस्य भारतनामदेवत्यः कमलभारगोत्रस्य नागेश्वरनामदेवस्य भवानामदेवत्यः उत्तरगोत्रस्य तिरुवेंकटकोटिनामदेवस्य त्रिवेणनामदेवत्यः नागेश्वरगोत्रस्य रामानामदेवस्य वीरनामदेवत्यः कमलनामदेवस्य नागावतीनामदेवस्य नागानामदेवत्यः कमलनामदेवस्य वीरनामदेवस्य कुलनामदेवत्यः वीरनामदेवस्य भास्करनामदेवस्य शंकरनामदेवत्यः कन्यागोत्रस्य रामकृष्णनामदेवस्य कमलनामदेवत्यः काशीविश्वनाथगोत्रस्य रामाजयनामदेवस्य देशकगोत्रस्य राजानामदेवस्य राधाभवानामदेवत्यः हरिगोत्रस्य वासुदेवनामदेवत्यः लक्ष्मीनामदेवत्यः वरदगोत्रस्य कृष्णनामदेवस्य लक्ष्मीनामदेवत्यः विनयगोत्रस्य जीवनामदेवस्य कुमारनामदेवत्यः कमलनामदेवस्य श्रीभद्रनामदेवस्य नागलक्ष्मीनामदेवत्यः मुखगोत्रस्य जीवनामदेवस्य लक्ष्मीनामदेवत्यः विनयगोत्रस्य विष्णुभद्रनामदेवस्य सीतामहालक्ष्मीनामदेवत्यः वरदगोत्रस्य नरसिंहनामदेवस्य सत्यनारायणनामदेवत्यः हरिगोत्रस्य कृष्णानामदेवस्य नागनामदेवत्यः विपुलगोत्रस्य वेंकटेश्वरनामदेवस्य विजयनामदेवत्यः विपुलगोत्रस्य वेंकटेश्वरनामदेवस्य विक्रमनामदेवत्यः गोविन्दगोत्रस्य रंगानामदेवस्य रमादेवनामदेवत्यः जयनामदेवस्य त्रिभुवनामदेवस्य लक्ष्मीनामदेवत्यः इंद्रगोत्रस्य नामदेवस्य कुमारनामदेवत्यः विपुलगोत्रस्य कृष्णानामदेवस्य सीतामहालक्ष्मीनामदेवत्यः विपुलगोत्रस्य लक्ष्मीनामदेवस्य सीतानामदेवत्यः पुट्टगोत्रस्य लक्ष्मीनामदेवस्य वेंकटरामनामदेवत्यः विपुलगोत्रस्य राजजगन्नामदेवस्य लक्ष्मीनामदेवत्यः कमलनामदेवस्य रामनामदेवस्य कनकनामदेवत्यः नामदेवस्य व्यानामदेवस्य नामदेवत्यः जनगणगोत्रस्य जनवाजनामदेवस्य वेणीधरनामदेवस्य नामदेवस्य योगनामदेवस्य विजयनामदेवस्य वरदगोत्रस्य जनवाजनामदेवस्य नंदनामदेवस्य लोकगोत्रस्य नागेश्वरनामदेवस्य नपूर्णामदेवस्य उल्लाखगोत्रस्य रामानामदेवस्य वीरेन्द्रनामदेवस्य वीरेन्द्रनामदेवस्य वीरगोत्रस्य सीतानामदेवस्य तेजस्वीनामदेवस्य वीरगोत्रस्य राघवेन्द्रनामदेवस्य विजयनामदेवस्य मुखगोत्रस्य कृष्णानामदेवस्य वेंकटनामदेवस्य वीरगोत्रस्य वैष्णवस्य नामदेवस्य वेणुगोत्रस्य वेणुगोत्रस्य
Bhagavatasya Navajana Bhagavatasya Navajana Surya Navajana Bhagavatasya Bhagavatasya Navajana Bhagavatasya Vishnu Navajana Bharam Navajana Bhagavatasya Vijay Navajana Kamal Navajana Nagani Navajana Swadi Navajana Bhagavatasya Navajana Alivay Navajana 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 Surya Navajana Bhagavatasya Achana Navajana Navajana Bhagavatasya Navajana Karavatasya
नामधेयस्य जनगणनामधेयस्य राधानामधेयस्य रुक्मिणीनामधेयस्य अवधूतपुत्रस्य वेंकटेश्वर नामधेयस्य मृदुकुमारनामधेयस्य भद्रनाथपुत्रस्य रङ्गराजनामधेयस्य नागरत्नामधेयस्य नाभिलपुत्रस्य रमेशनामधेयस्य मञ्जुनामधेयस्य कोणापुत्रस्य नागेश्वरनामधेयस्य पद्मावतीनामधेयस्य नागमनेत्रपुत्रस्य तर्कैनामधेयस्य विक्रमनामधेयस्य कोणापुत्रस्य रामानामधेयस्य रक्तनामधेयस्य उपालपुत्रस्य रामानामधेयस्य रामकृष्णनामधेयस्य जपालपुत्रस्य सीतारामनामधेयस्य नीलनामधेयस्य पद्मावतीस्य वेंकटेश्वरनामधेयस्य सुब्रह्मण्यनामधेयस्य जयपुरपुत्रस्य वेंकटकृष्णनामधेयस्य श्रावणनामधेयस्य जयपुरपुत्रस्य रायकृष्णनामधेयस्य गौतमनामधेयस्य चित्रपटपुत्रस्य वेंकटेश्वरनामधेयस्य लक्ष्मीवसुन्धरादेवनामधेयस्य पुट्टापुत्रस्य दिनेन्द्रनामधेयस्य कृष्णनामधेयस्य उदयपुरपुत्रस्य वेंकटनामधेयस्य लिङ्गमनामधेयस्य गन्धर्वपुत्रस्य विष्णुप्रदासनामधेयस्य देवनामधेयस्य शिवपुत्रस्य वेंकटेश्वरनामधेयस्य वेंकटदेवनामधेयस्य पितामहपुत्रस्य राजेन्द्रबाबुनामधेयस्य पितामहपुत्रस्य अश्वरोहिमानगोरिवादस्य दक्षिणपुत्रस्य भारतनामधेयस्य श्रावणनामधेयस्य भद्रदत्तपुत्रस्य वेंकटरत्नामधेयस्य सरितानामधेयस्य मधुरपुत्रस्य लक्ष्मीनामधेयस्य वेंकटनामधेयस्य काकटपुत्रस्य नीलनामधेयस्य वाणीनामधेयस्य वेंकटपुत्रस्य कृष्णानामधेयस्य वासवनामधेयस्य पडिपरपुत्रस्य वेंकटेश्वरनामधेयस्य सुकुमारनामधेयस्य श्रीनिलपुत्रस्य महेश्वरनामधेयस्य नवरदानामधेयस्य जनपरपुत्रस्य नागकृष्णनामधेयस्य वेंकटनामधेयस्य रघुमहापुत्रस्य लक्ष्मीनारायणनामधेयस्य सुशीलनामधेयस्य कमलनामधेयस्य कृष्णकुमारनामधेयस्य कल्याणगोपीनामधेयस्य रमादेवीनामधेयस्य कोणापुत्रस्य देवप्रसादनामधेयस्य लक्ष्मीनामधेयस्य चिरपरपुत्रस्य बाहुनामधेयस्य नागनामधेयस्य पवनचक्रपुत्रस्य राजेन्द्रबाबुनामधेयस्य रमादेवीनामधेयस्य येलवरपुत्रस्य वेंकटनामधेयस्य स्वाधीनामधेयस्य येलपुत्रस्य नागेन्द्रनामधेयस्य कृष्णनामधेयस्य वेदभारपुत्रस्य वसुरेन्द्रनामधेयस्य लक्ष्मीनामधेयस्य श्रीपालपुत्रस्य सत्यमेवेंकटनामधेयस्य ददानामधेयस्य वेदभारपुत्रस्य रामारावनामधेयस्य वेंकटनामधेयस्य कृष्णनामधेयस्य दरेकनामधेयस्य लोकपुत्रस्य रमेशनामधेयस्य सुधानामधेयस्य कमलनामधेयस्य कृष्णनामधेयस्य सुधानामधेयस्य गोपचरणनामधेयस्य गोविन्दनामधेयस्य धनुर्पुत्रस्य अशोकनामधेयस्य भार्गवीनामधेयस्य कमलनामधेयस्य गोविन्दनामधेयस्य रजनीनामधेयस्य कमलनामधेयस्य जयलक्ष्मीनामधेयस्य रुद्रामधेयस्य त्रिलक्ष्मीनामधेयस्य प्रकटपुत्रस्य मुत्तैमानामधेयस्य शेषकुमारनामधेयस्य भोजपुत्रस्य शुभराजनामधेयस्य वेंकटनामधेयस्य लक्ष्मीकुमारनामधेयस्य अचुरस्य नीलपुत्रस्य वेंकटेश्वरनामधेयस्य ब्रह्मनामधेयस्य माधवपुत्रस्य जगदीशनामधेयस्य विजयनामधेयस्य चित्रपटपुत्रस्य संदीपकुमारनामधेयस्य सुजयनामधेयस्य भूमिनामधेयस्य नारायणपुत्रस्य आंजनेयनामधेयस्य वसन्तनामधेयस्य कमलनामधेयस्य उज्जयनामधेयस्य रामचन्द्रनामधेयस्य दण्डनामधेयस्य उदयनामधेयस्य नीलनामधेयस्य मुद्रानामधेयस्य कोटनामधेयस्य वाणीनामधेयस्य कमलनामधेयस्य वेंकटेश्वरनामधेयस्य वेंकटसत्यनामधेयस्य कौण्डिन्यमहापुत्रस्य जयप्रदानामधेयस्य लक्ष्मीनामधेयस्य जयगणनामधेयस्य आंजनेयनामधेयस्य रामनामधेयस्य जयगणनामधेयस्य वरराजनामधेयस्य धृतमनामधेयस्य विभागपुत्रस्य धृतवाजनामधेयस्य पद्मावतीनामधेयस्य चन्द्रशेखरनामधेयस्य लक्ष्मीनामधेयस्य वेंकटरञ्जनीनामधेयस्य वेंकटनामधेयस्य माधवपुत्रस्य रामकृष्णनामधेयस्य नागरनामधेयस्य कुमारपुत्रस्य रामगौडनामधेयस्य माधवेन्द्रनामधेयस्य कमलनामधेयस्य हनुमन्तनामधेयस्य वीणानामधेयस्य पडिपरपुत्रस्य वेंकटेशनामधेयस्य कल्याणीनामधेयस्य नमस्य पुत्रस्य राजेन्द्रनामधेयस्य नौषानामधेयस्य गंगाधरपुत्रस्य विजयनामधेयस्य नागरनामधेयस्य जनेन्द्रपुत्रस्य दुर्गानामधेयस्य लक्ष्मीनामधेयस्य जनेन्द्रपुत्रस्य वेंकटेश्वरनामधेयस्य राधानामधेयस्य मुद्रापुत्रस्य वेंकटकृष्णप्रदानामधेयस्य कमलनामधेयस्य वेणुनामधेयस्य गोपालनामधेयस्य पडिपरपुत्रस्य कृष्णनामधेयस्य माधवीनामधेयस्य लोकपुत्रस्य वेंकटेश्वरनामधेयस्य कृष्णवीरनामधेयस्य जयपुरपुत्रस्य श्रीनिवासरावनामधेयस्य सत्यमित्रनामधेयस्य जयगौरपुत्रस्य वेंकटेनामधेयस्य संस्कृतनामधेयस्य वेंकटेश्वरनामधेयस्य विजयनामधेयस्य जनेन्द्रपुत्रस्य रामकृष्णनामधेयस्य नागरनामधेयस्य जलेन्द्रपुत्रस्य नरेन्द्रनामधेयस्य राणीनामधेयस्य पडिपरपुत्रस्य सीतारामनामधेयस्य रजनीनामधेयस्य लघुलपुत्रस्य नारायणनामधेयस्य रामनामधेयस्य जलेन्द्रपुत्रस्य मनोहरनामधेयस्य लीलावतीनामधेयस्य भोजपुत्रस्य विजयनामधेयस्य वेंकटरामनामधेयस्य विप्लवपुत्रस्य विजयकुमारनामधेयस्य चन्द्रनामधेयस्य
नामधस्य तारिगुडोत्रस्य वेणुगोपालनामधस्य सुधारणामधस्य कमलनामधस्य आञ्जनेयनामधस्य नामधस्य कमलनामधस्य गोपालकृष्णामधस्य तन्दूरानामधस्य कमलनामधस्य लीलानामधस्य पद्मावतीनामधस्य जयपालनामधस्य केशवनामधस्य रत्ननामधस्य श्रीमस्तनामधस्य माधवनामधस्य राजेश्वरीनामधस्य पचनामधस्य राजेन्द्रनामधस्य वाणीनामधस्य जयगुरुमधस्य त्रिपुरानामधस्य त्रिलक्ष्मीनामधस्य विपलमधस्य रामकृष्णामधस्य राघवनामधस्य भारद्वाजमधस्य आञ्जनेयनामधस्य भगवानामधस्य कमलनामधस्य वेंकटेश्वरनामधस्य तिरुपतिनामधस्य मुद्रानामधस्य श्रीनिवासनामधस्य वेंकटेश्वरनामधस्य सुरमधस्य रामनामधस्य नवनामधस्य श्रीमदमधस्य जमनामधस्य दुर्गानामधस्य जयगणवतमधस्य निर्भरनामधस्य कृष्णकुमारनामधस्य कमलनामधस्य वेंकटेश्वरनामधस्य जमनामधस्य कमलनामधस्य आञ्जनेयनामधस्य वेंकटेश्वरनामधस्य तिरुपतिनामधस्य मनमोहरनामधस्य वेंकटेश्वरनामधस्य रामादेवनामधस्य कलकटनामधस्य भोजनामधस्य रंगनामधस्य जयवासनामधस्य हरणानामधस्य कलिनामधस्य त्रिपुरानामधस्य कवितानामधस्य मणिनामधस्य वेंकटेश्वरनामधस्य त्रिपुरानामधस्य चन्द्रनामधस्य राममोहननामधस्य स्वप्नानामधस्य कमलनामधस्य अनन्तनामधस्य जयकुमारनामधस्य कमलनामधस्य लक्ष्मीनारायणनामधस्य नारायणनामधस्य रजनामधस्य रामनामधस्य श्रीकन्यानामधस्य परधर्मधस्य स्वामीनामधस्य वेंकटनामधस्य कलामधस्य नागेश्वरनामधस्य कोटेश्वरीनामधस्य कनमरमधस्य सीतारामनामधस्य गिरिवासनामधस्य कृष्णकुमारनामधस्य रघुनामधस्य हरिनामधस्य वसन्तनामधस्य मुद्रानामधस्य गुरुप्रसादनामधस्य प्रधाननामधस्य जडनामधस्य केशवनामधस्य ज्योतिनामधस्य वेन्द्रनामधस्य नागेश्वरनामधस्य भद्रनामधस्य वेलामधस्य वेलामुद्रामधस्य कृष्णकुमारनामधस्य वीरमाधवधस्य वेंकटेश्वरनामधस्य सुधीरनामधस्य वेलकटनामधस्य निवारनामधस्य राजराजेश्वरीनामधस्य जगन्नाथनामधस्य कोटेश्वरनामधस्य राघवनामधस्य दाननामधस्य कनकवरमधस्य रामाञ्जनेयनामधस्य गोपीकुमारनामधस्य वेलामधस्य निवारनामधस्य विशालनामधस्य कपालमधस्य नामधस्य पूर्वनामधस्य दुर्गानामधस्य कनकवरमधस्य मंत्रिनामधस्य रामचन्द्रनामधस्य यरुणामधस्य वेंकटकृष्णानामधस्य लक्ष्मीनामधस्य कमलनामधस्य भगवतीनामधस्य वेंकटजयकुमारनामधस्य कनकवरमधस्य जयवासनामधस्य रामादेवनामधस्य विभूतिनामधस्य नगेशबाबुनामधस्य लक्ष्मीनामधस्य श्रीधरनामधस्य रामचन्द्रनामधस्य गोपालकृष्णानामधस्य हरिभागवतस्य राघवेश्वरनामधस्य राधानामधस्य सुरमधस्य आञ्जनेयनामधस्य वैरीनामधस्य वरदनामधस्य सत्यनारायणनामधस्य सौभाग्यवतीनामधस्य कमलनामधस्य गिरिवासनामधस्य लक्ष्मीनामधस्य अपारनामधस्य विजयनामधस्य चन्ननामधस्य कृष्णनामधस्य बलनामधस्य कश्यपनामधस्य रामदेवनामधस्य जयनामधस्य शुद्धनामधस्य राघवेनामधस्य जोबानामधस्य भद्रेनामधस्य जिनवासनामधस्य कृष्णकुमारनामधस्य मुद्रानामधस्य देवेश्वरनामधस्य विलेश्वरीनामधस्य कमलनामधस्य जिनवासनामधस्य भावीनामधस्य श्रीरंजनवतस्य नागराजनामधस्य नामधस्य तोषनवतस्य रामनामधस्य इंद्रनामधस्य चित्रप्रभवतस्य मधुसूदननामधस्य श्रीदेवीनामधस्य मित्रप्रभवतस्य धनवासनामधस्य विजयनामधस्य वसन्तप्रभवतस्य श्रीनामधस्य हरिनामधस्य चन्द्रिकानामधस्य पुत्रनामधस्य साईवासनामधस्य श्रीनामधस्य अहिवासनामधस्य चन्द्रिकानामधस्य वकारनामधस्य वक्रनामधस्य वेन्द्रवतस्य नन्देनामधस्य रङ्गेनामधस्य हनुमन्तनामधस्य राजेश्वरीनामधस्य हरिनामधस्य सीतारामनामधस्य वेंकटनामधस्य धर्मनामधस्य मधुरनामधस्य सीतारामनामधस्य सुब्बानामधस्य भारद्वाजमधस्य सुब्बानामधस्य वेंकटनामधस्य जयनामधस्य नागेश्वरनामधस्य पद्मावतीनामधस्य चन्द्रमहाराजमधस्य जगन्नाथनामधस्य रामकृष्णामधस्य वेणुगोपालनामधस्य वेणुगोपालनामधस्य हरणानामधस्य राघवनामधस्य वेणुगोपालनामधस्य मुरलीकृष्णामधस्य कृष्णकुमारनामधस्य राघवनामधस्य परिमलनामधस्य जयनामधस्य वेंकटलक्ष्मीनामधस्य राघवनामधस्य भोमञ्जवतस्य जिनवासनामधस्य राणीनामधस्य राघवनामधस्य कपालवतस्य पद्मानामधस्य ज्योतिनामधस्य राघवनामधस्य पालनवतस्य सत्याग्रनामधस्य राधानामधस्य राघवनामधस्य परिमलवतस्य बाबुलनामधस्य विजयनामधस्य राघवनामधस्य पुट्टालवतस्य गोपीनामधस्य लक्ष्मीनामधस्य राघवनामधस्य माधववतस्य नागनामधस्य राघवनामधस्य राघवनामधस्य पट्टलवतस्य कृष्णानामधस्य इंदोरामधस्य राघवनामधस्य
गन्धमलयमार्गोत्रस्य श्रीनिवासरामदेस्य देवीनामदुर्ग्याधवनमस्य गन्धसनमोत्रस्य शिवकुमारनामदेस्य मेघान्तमनामदुर्ग्याधवनमस्य गंगारामदेस्य त्रिपुराजनामदेस्य राणीनामदुर्ग्याधवनमस्य पडिमार्गोत्रस्य पवनदुर्गस्य नामदेस्य नमदानामदुर्ग्याधवनमस्य अच्युतोजनामस्य कण्डकलोत्रस्य भद्रगणामदेस्य शिशुकलनामदुर्ग्याधवनमस्य छन्दमोत्रस्य अंगारामदेस्य राजनामदुर्ग्याधवनमस्य मण्डेपणमोत्रस्य जगत्प्रेणामदुर्ग्याधवनमस्य इंद्रमावोत्रस्य भट्टारनामदुर्ग्या कृष्णनामदुर्ग्याधवनमस्य रङ्गनामदुर्ग्या माधवनामदुर्ग्याः पत्रवदस्य नामदुर्ग्या शुक्लानामदुर्ग्या पत्रवदस्य नामदुर्ग्या लक्ष्मीनामदुर्ग्या भास्यवदस्य चन्द्रनामदुर्ग्या विमाननामदुर्ग्या देवनामदुर्ग्या विभावदस्य कृष्णकल्याणनामदुर्ग्या वेदनामदुर्ग्या जयवदस्य देवारामराजनामदुर्ग्या राजनामदुर्ग्या सरानामदुर्ग्या कृष्णनामदुर्ग्या राजेन्द्रनामदुर्ग्या रुद्राक्षवदस्य नागानामदुर्ग्या लेखनामदुर्ग्या चन्नीनामदुर्ग्या नामदुर्ग्या नामदुर्ग्या पूर्णनामदुर्ग्या कृष्णमुद्रामदुर्ग्या दुर्गानामदुर्ग्या रमणनामदुर्ग्या त्रिपुरानामदुर्ग्या जलक्रामदुर्ग्या जयवदस्य जयनामदुर्ग्या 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 रामगोपालनामदुर्ग्या रामगोपालनामदुर्ग्या मार्कण्डेयवदस्य दुर्गामदुर्ग्या विवाहनामदुर्ग्या विवाहवदस्य नागकृष्णनामदुर्ग्या रामदुर्ग्या मणिवत्रमदुर्ग्या अशोकायनामदुर्ग्या लक्ष्मीभवानामदुर्ग्या कमलनामदुर्ग्या श्रीनिवासरामनामदुर्ग्या वेंकटनामनामदुर्ग्या वेंकटनामनामदुर्ग्या हिंदवदस्य जयवदस्य मलयनामदुर्ग्या कृष्णकुमारनामदुर्ग्या महाराजवदस्य विवाहनामदुर्ग्या विवाहवदस्य सत्यनारायणनामदुर्ग्या सत्यनारायणनामदुर्ग्या कौंडलवदस्य वामहेश्वरनामदुर्ग्या प्रमेयनामदुर्ग्या रामस्य उत्तरनामदुर्ग्या वेंकटनारायणनामदुर्ग्या वेंकटनामदुर्ग्या प्रभावदस्य नामदुर्ग्या ज्योतिनामदुर्ग्या हरनामदुर्ग्या विभक्तनामदुर्ग्या प्रदानामदुर्ग्या वेंकटनामदुर्ग्या कुमारनामदुर्ग्या गंगानामदुर्ग्या बालवरेश्वरनामदुर्ग्या वेंकटनामदुर्ग्या वेंकटेश्वरनामदुर्ग्या वेंकटेश्वरनामदुर्ग्या नामदुर्ग्या कुमारनामदुर्ग्या राधानामदुर्ग्या रामस्य मौर्यनामदुर्ग्या कुटुंबनामदुर्ग्या स्वाधीनामदुर्ग्या रामस्य जलानामदुर्ग्या जयकुमारनामदुर्ग्या रजनीनामदुर्ग्या भगवानामदुर्ग्या सत्यं भावनामदुर्ग्या चन्द्रभगवानामदुर्ग्या रामस्य कान्तानामदुर्ग्या भगवानामदुर्ग्या ज्योतिनामदुर्ग्या भगवानामदुर्ग्या जलाधरनामदुर्ग्या उदारनामदुर्ग्या रामस्य कौण्डिन्यमहाराजनामदुर्ग्या मंगलनामदुर्ग्या धर्मामदुर्ग्या गंधर्वदस्य हरिप्रसादनामदुर्ग्या जयकुमारनामदुर्ग्या वीरभगवदस्य जीवानामदुर्ग्या स्वप्नानामदुर्ग्या विवाहदस्य वेदवास्करामदुर्ग्या रामनामदुर्ग्या लग्नवदस्य सत्यनारायणनामदुर्ग्या क्षमनामदुर्ग्या रामस्य वेदवारवदस्य मंगलनामदुर्ग्या सत्यनामदुर्ग्या रामस्य वशिष्ठवदस्य रोजानामदुर्ग्या जयनामदुर्ग्या जयविजयनामदुर्ग्या कनकवदस्य रामप्रदानामदुर्ग्या राजेन्द्रनामदुर्ग्या रामस्य पौर्णवदस्य कंडनामदुर्ग्या कृष्णकुमारनामदुर्ग्या कात्यायनामदुर्ग्या शुभनवदस्य जयजन्माजनामदुर्ग्या राजेन्द्रनामदुर्ग्या रामस्य परिवारवदस्य रामबाणामदुर्ग्या दानामदुर्ग्या रामस्य पुत्रवदस्य सत्यनारायणनामदुर्ग्या सरस्वतीनामदुर्ग्या रामस्य पुत्रवदस्य चन्द्रदेवनामदुर्ग्या लक्ष्मीनामदुर्ग्या रामस्य सुखीनामदुर्ग्या वेंकटेश्वरनामदुर्ग्या गौरवदस्य भास्करनामदुर्ग्या सुराजनामदुर्ग्या जयवदस्य रामप्रदानामदुर्ग्या दुर्गामदुर्ग्या श्रीवासनामदुर्ग्या लक्ष्मीनामदुर्ग्या रामदवदस्य रामभावनामदुर्ग्या जयनामदुर्ग्या रजनीनामदुर्ग्या प्रतापनामदुर्ग्या कान्तनामदुर्ग्या जयवदस्य राजेन्द्रनामदुर्ग्या रामस्य श्रीवदस्य मोहननामदुर्ग्या वामदेवनामदुर्ग्या रामस्य उदयनामदुर्ग्या रामकृष्णानामदुर्ग्या शुभलक्ष्मीनामदुर्ग्या रामस्य पट्टानामदुर्ग्या महारामकृष्णानामदुर्ग्या विजयनामदुर्ग्या रामस्य उदयनामदुर्ग्या रामदवनामदुर्ग्या विजयनामदुर्ग्या कमलनामदुर्ग्या बालनामदुर्ग्या रामस्य कमलनामदुर्ग्या वेंकटेश्वरनामदुर्ग्या कृष्णकुमारनामदुर्ग्या राधाकृष्णनामदुर्ग्या रामनामदुर्ग्या कृष्णानामदुर्ग्या कमलनामदुर्ग्या रामस्य मुद्रावदस्य पुंडरीकावदस्य रामनामदुर्ग्या रामस्य पुट्टावदस्य कृष्णानामदुर्ग्या जयनामदुर्ग्या रामस्य मुद्रावदस्य समुद्रनामदुर्ग्या रामदुर्ग्या रामस्य मुद्रावदस्य नागरिकनामदुर्ग्या वेंकटनामदुर्ग्या रामस्य मुच्चलवदस्य माधवनामदुर्ग्या चन्द्रनामदुर्ग्या रामस्य नगरवदस्य नागरिकनामदुर्ग्या कृष्णानामदुर्ग्या रामस्य मुद्रावदस्य मुरारिनामदुर्ग्या पुट्टानामदुर्ग्या रामस्य नगरवदस्य कृष्णानामदुर्ग्या द्रवनामदुर्ग्या रामस्य वशिष्ठवदस्य जयकुमारनामदुर्ग्या राणीनामदुर्ग्या रामस्य कलेवदस्य बालनामदुर्ग्या सत्यनारायणनामदुर्ग्या ईश्वरनामदुर्ग्या पुराणवदस्य रत्नानामदुर्ग्या पद्मावतीनामदुर्ग्या कान्तवदस्य वेंकटनामदुर्ग्या अपमनामदुर्ग्या गमनवदस्य रामकृष्णानामदुर्ग्या नागरनामदुर्ग्या निर्वदस्य राजदेवनामदुर्ग्या स्मरणेनामदुर्ग्या विष्णुवदस्य नामदुर्ग्या वेंकटनामदुर्ग्या सागरमस्य नामदुर्ग्या रामकृष्णानामदुर्ग्या रामस्य पुट्टावदस्य जयनामदुर्ग्या कृष्णनामदुर्ग्या रामस्य उदयनामदुर्ग्या नामदुर्ग्या भगवानवदस्य श्रीवेंकटनामदुर्ग्या जयनामदुर्ग्या रामस्य गौरवदस्य रामस्य रामनामदुर्ग्या रामस्य निरसनवदस्य येवानामदुर्ग्या जयनामदुर्ग्या रामस्य गुरुसनवदस्य जयनामदुर्ग्या जयनामदुर्ग्या रामस्य अभियानवदस्य जयनामदुर्ग्या जयनामदुर्ग्या रामस्य श्रीसनवदस्य नामदुर्ग्या जयनामदुर्ग्या रामस्य
राम नामधस्य शांतकुमार नामधस्य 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 रामदेव नामधस्य केवल नामधस्य जगन्नाथस्य नामधस्य त्रिवेण नामधस्य ज्ञातरंतोज नामधस्य विमलवत्रस्य वेंकटेश्वर नामधस्य लाभे नामधस्य ब्रह्मस्य एडबालवत्रस्य नामधस्य उमा वल्लभ नामधस्य जय श्री राम देवत्याख्यानस्कर्य दैत्य विजयाभय लोकेत्रयानां जातकं नादवलदत्यद्ध श्री रामदेवमेघ रावणकेतुस्वामेवलाभ्यो नमो नमः यजाशक्ते गाया विजयगां जगदिष्टे ओम नाम्यायस्त्रवेदे दुष्टरस्त्वभरुष्टयो भवाभारुष्टरङ्गदे दरिद्रावन्नोकारः दुष्णारस्त्वस्त्वबाधनः सुरभिनामकारद्धरणः आयोगमुदेकारः ओम नमो भगवतेन्द्राय ओम नमस्ते रुद्रमन्य उदोधाय नमो नमः नमस्ते सुरमणे भाव्याय मुदते नमः याधयस्तवदभः सुमन्ववदे नमः शिवाद्रव्याय हृदयाय रुद्रवदयाय रुद्रदेवादर रघुरामावगाधने दयास्तवभानन्दमयाय गुरुराजयाय रामचन्द्रनन्दहस्ते नवरस्तवे नमः महाजगन्धे पुरं जगद्वेद विजरास्पागरदास्तावधाने दानस्तरभवित्यगले कृतवनाधिपत्यभूतिरक्तावबोधय विषमहे सर्वाहन्निभ्य सर्वाहास्मयादुराज्ञामरोजस्तामरोदरमदमप्रक्षमन्त्रः ये जयमानो भद्राभिलोलक्षदात्रत्रवेयां सव्यावस्तारेण प्रेमावलायः भोग अदुरन्ददुर्धायः तैनं विश्वाभूतानि सदस्वामयानः नमः सुरेन्द्रेवाय शास्त्राक्षाय अतो ये सुरद्वारोहं देव्यावरं नमो नमः प्रवन्निसन्दरस्तो हयास्योग्यं याश्चरे विश्वहयमपरोदो भगवः अवलक्ष्यनस्प्रगं सहस्राक्षरे हृदयदल्लामुखाधिवानुश्चमनाभ विद्यन्तनक्यवत्यवदल्यो भगवागमद हरेकृष्णस्केशवादुरस्त्रमङ्गले यादे हेदुर्मे उत्तमहस्ते भोवदेन्द्रः जयास्मान् विष्णुदुष्टवेज्ञावृभ्य नमस्ते स्वाहाय अनादराय विष्णवे भवाभ्यां मुद्रे नमो बाहुभ्यां मुद्रे परदेवं नमो नमस्ते विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय गगनकाय मृत्युंजयाय देवेश्वराय सदाशिवाय महादेव